इदिनी अहिर्विघ्नसंहितायाः त्रयोदशोऽध्यायः। त्रयोदशेऽध्याये प्रमाणार्थनिरूपणम्। नारदः नमस्ते देवदेवेश नमस्ते मरुतां पते भवानी पतये तुभ्यं नमस्ते वृषकेतन वक्त्रकमलोद्भूता अर्थावद्धृता मया यत्कारणं जगदामाधारो जगतां च यः जगतां यत्प्रमाणं च त्रयं तदवधहरितं प्रमाणार्थमिदानीं मे वक्तुमर्हसि शङ्कर यस्य यादृक् यावांश प्रमाणस्य अर्थ इष्यति। एतावता यद्भवता प्रोक्तं नारदः कथयति कम् अहिर्बुद्ध्यं भगवन्तम् अहिर्बुद्ध्यं प्रति एतावता यद्भवता शिक्षितः तत्सर्वं मया अवधारितम्। अत्र अवधारितं जगतां कारणः आधारः प्रमाणविषये यत्किमपि प्रोक्तं तत्सर्वं मया अधिगतम्। इदानीं प्रमाणस्य अर्थं वक्तुमर्हति। यश्च यादृक् च यावांश प्रमाणस्य अर्थः इष्यते। प्रमाणः किं, प्रमाणः कीदृशः और कति प्रमाणानि सन्ति इति नारदस्य प्रश्नम्। अहिर्बुद्धे उवाच शृणु नारद तत्त्वेन प्रमाणस्य अर्थमुक्तमं विष्णुसङ्कल्पं मूलो यो बहुधा प्रविजृम्भते मितिरमा गदिता सद्भिः प्रकृष्टा मा प्रमास्मृता प्रकर्षश्च मितेः सोऽयं यद्यथार्थावधारणं धीसाधकतमं यत्तत् प्रमाणम् इति शब्दति। वैर्बुद्ध्य संहिता रीत्या प्रमाणस्य किं लक्षणं मृतिः मा गदिता मितिर्नाम मा मानं मीं मान इत्यसद्भिः प्रकृष्टा मा प्रमा स्मृता या प्रकृष्टा मितिः सा प्रमा प्रकर्षश्च मितेः सोऽयं यद्यदर्थावधारणम्। मितेः मानस्य प्रकृष्टत्वं किं प्रकर्षः किं यदि यद् यथार्थ अवधारणं यद्हितार्थावधारणं यद्हितार्थावधारणम् इति पाठभेदे यद् हितार्थावधारणं यत् श्रेयस्करं भवति तस्य धारणम् अर्थान्तरे यद् यथार्थ अवधारणं यथाधारणं मन वाणी इन्द्रियादिभ्यः यथा निश्चितं यथा गृहीतं तस्य अवधारणं भवति प्रकृष्टत्वं। मितेः मानस्य प्रकृष्टत्वम् इत्येव प्रमा इति शब्दस्य प्रमाण इति शब्दस्य निर्वचनं। धीसाधकतमं यत्तत् प्रमाणम् इति शब्दते। धीसाधकतमम् अन्येषु बहुषु प्रमाणेषु सत्सु यत् धी साधकं बुद्धि अध्यवसायात्मिकाया बुद्धि अध्यवसाय व्यापारे यत् सः साधकतमं तस्य प्रमाणम् इति नाम। श्रीचरणः अत्र बुद्धिशक्तिरेव प्रमाणः वर्तते वा इत्र धीसाधकतमम् इति धीसाधकतमं बुद्धेः साधकतमं बुद्धिशक्त्या इति बुद्धि निश्चयात्मिका बुद्धिर्भवति अध्यवसायात्मिका तस्मिन् अध्यवसाय कर्मणि यत् साधकतमं भवति तत्तत् प्रमाणम् इति शब्दति। प्रत्यक्षादिकम् प्रमाणार्थस्वरूपम् आदौ यत् प्रोक्तं प्रमाणं यच्च किं प्रमाणं यच्च। इदानीं यादृक् इत्यस्य प्रत्युत्तरं भवति प्रमाणार्थस्वरूपं प्रमाणेन अर्ध्यते यद्धि स प्रमाणार्थ उच्यते। प्रमाणार्थः किं प्रमाणेन यत् अर्ध्यते प्रमाणस्य विषयः प्रमायाः विषयः प्रमाणेन यदर्ध्यते यदि स प्रमाणार्थ उच्यते यत् पुंसो हितमत्यन्तं सर्वदेशेषु सर्वदा स प्रमाणार्थ इष्टो अत्र सद्वेधा व्यवतिष्ठते। पुंसां हितकर तत्र पाठान्तरभेदे हितार्थावधारणं प्रमाणे प्रकृष्टत्वं प्रमाणं
प्र उपसर्गपूर्वकं मीङ् माने मितिः मा इति धातुः वर्तते। तत्र प्रकृष्टत्वं नाम यद्यथा अर्थावधारणं यदवा हितार्थावधारणम् उभयत्र प्रकृष्टत्व इति पदं सुसंगतम्। सी स प्रकृष्टत्वं सिद्धि साधकतमं स्पष्टं प्रमाणार्थस्वरूपम्। तो प्रमाणेन यद अर्ह्यते तत् प्रमाणार्थम्। आदौ प्रमाणं निरूप्य तदनं प्रमाणस्य प्रमाणेन किम् अर्ह्यते तस्य निरूपणं भवति। सप्रमाणार्थः कतिविधः द्विप्रकारः हितं च साधनं च। हितं च साधनं चेति तयोस्तत्त्वमिदं शृणु। हितं किम् आत्यन्तिके निवृत्तिस्तु पुरुषो या दुःखसन्ततेः तयोपलक्षितं नित्यं सुखं यत् तद्धितं स्मृतम्। प्रमाणार्थः एकस्तु हितता हितत्वं हितत्वं यत् दुःखस्य सन्ततिः दुःखस्य यत् सातत्यं वर्तते दुःखस्य तस्य आत्यन्तिकी निवृत्तिः। एकस्तु तात्कालिकी निवृत्ति भवति सांख्यकारिका दृशा सा चेदपार्था इत्यादिवत् किं दुःखत्रयाभिघाता जिघासा तद्वत् नहीं, किंतु आत्यन्तिकी निवृत्ति पुंसः या दुःखसन्तानस्य त्रिविध दुःखस्य तापस्य आत्यन्तिकी निवृत्तिः भवति और तया आत्यन्तिक निवृत्तिरेव परमानंद प्राप्तिः। प्रमाणस्य हितं प्रमाणे हितं किं यया या दुःखसन्ततेः आत्यन्तिकी निवृत्तिः और आत्यन्तिकी निवृत्त्या यत् नित्यं सुखं यत् उपलक्षितं परमानंद प्राप्तिः सर्वानर्थ निवृत्तिः सह भुवौ। परमानंद प्राप्तिरेव सर्वानर्थ निवृत्तिः सर्वानर्थ निवृत्तिरेव परमानंद प्राप्तिः। तो नित्यं यत् सुखं भवति तद्हितं स्मृतम्। प्रमाणार्थे हितं किं भवति इति स्पष्टं जातम्। इदानीं साधनं द्वितीयः प्रकारः प्रमाणार्थस्य साधनं साधनस्वरूपं तस्य यो व्यभिचारेण साधनत्वं प्रपद्यते हितसाधनमित्युक्तं सोऽर्थो वेदान्तपारगैः। तस्य प्रमाणस्य यव दुःखनिवृत्तेः अव्यभिचारेण साधनत्वं प्रपद्यते हितसाधनमित्युक्तः सो अर्थो वेदान्तपारगैः। अब तस्य इत्यस्य अन्वयः केन भविष्यति अस्य हिंदी पठ्यताम्। उस सुख का व्यभिचार रहित साधन ही हित साधन है, ऐसा अर्थ वेदांत के निष्णात विद्वानों ने किया। तो तस्य इति पदस्य सुखस्य इति इत्यनेन अन्वयः स्यात्। हितस्वरूपस्य याथात्म्यं किं नाम हितस्वरूपं स्वस्वरूपं यत् पुंसो हितं सुखमुदीरितं भगवन्मयता सास्य भगवत्ता पराह्वया। यत् हितस्वरूपं यत्र आत्यन्तिकी निवृत्तिः परमानंद प्राप्तिः यत् प्रोक्तं तत् सुखं कीदृशं भगवन्मयता। यतो एकस्मिन् भगवती एव सर्वानर्थानां निवृत्तिः परमानन्दस्य च प्राप्तिः। भगवान् स्वयमेव परमानन्दः भगवती दुःखाभावश्च वर्तते। अतएव भगवन्मयता सास्य सा नाम हितस्वरूपत्वं सा भगवन्मयता भगवत्ता पराभया। भगवत्ता यद्वा भगवन्मयता तस्य स्वरूपं तस्य हितस्य हितरूप हितस्वरूपं यत् प्रोक्तं प्रमाणार्थम् एक प्रकारं प्रमाणार्थं तद्भवति भगवन्मयता यद्वा भगवत्ता। साधनद्वैविध्यं साधनम् अस्मिन् समर्पकत्वेन सर्वानर्थ सुखिता नित्य सुखस्य यो अव्यभिचारेण साधनत्वं प्रपद्यते हित साधनम् इत्युक्तः सोऽर्थो वेदान्तपारगैः। इदानीं साधनम् अपि द्विविधम् अत्यन्त साधनं परपरः धर्म विधा ज्ञानं द्वेका धर्म इत्यपरा विधा। धर्म इति एकः धर्मः अत्यन्त साधनम् और विधा ज्ञानं और धर्मः। तस्य द्विधा साधनं भवति द्विधा व्यवस्थितं विधा ज्ञानम् एकस्तु विधा ज्ञानं द्वितीयं धर्मः।
तयोर्धर्म हेतुमद्भावः हेतुमद्धेतुभावस्तु विधयोरनयोः स्मृतः। It's तो 5 o'clock. विधा ज्ञानम विधि ज्ञानम व विधा ज्ञानम विधा ज्ञानम और धर्म इत्यनयोर हेतु हेतुमद्भावः। ज्ञानम हेतुमत् अर्थात विधा ज्ञानम हेतुमत् एका विधा ज्ञानम अपरा विधा धर्म। हाँ अपरः धर्म। हाँ ज्ञानम द्वैविध्यम साक्षात्कारमयम अपरोक्षमयम। हेतु हेतुमद्भावः और ज्ञानम हेतुमत् तस्य द्विधा व्यवस्थितिः साक्षात्कारमयम अपरम परोक्षम ज्ञानम। साक्षात्कारमयम परोक्षम इति द्विविधं ज्ञानम ज्ञानम नाम अस्मिन् प्रसंगे विधा ज्ञानम तयोरपि हेतु हेतुमद्भावः साक्षात् ज्ञानस्य अपरोक्ष ज्ञानस्यापि हेतु हेतुमद्भावः। अर्थात अपरोक्ष ज्ञाने साक्षात्कारः हेतुः साक्षात्कारे अपरोक्षः परोक्षं ज्ञानं हेतुः परोक्ष ज्ञाने साक्षात्कारः हेतुः हेतुमत्परोक्षं यत् परोक्षं हेतुरुच्यते। अपरोक्षम अर्थात साक्षात्कारं तत् हेतुः परोक्षं हेतु तस्य साक्षात्कारस्य हेतुः परोक्षं ज्ञानम्। यदि पूर्वमेव ज्ञातं न स्यात् सदादिविशिष्टाः इत्यादि गुणवान् यत् परोक्षतया यत् ज्ञानं यदानीं पूर्वमेव न स्यात् तो साक्षात्कारे अपरोक्षे तस्य बोधः न भवितुमर्हति। कर्मणां ज्ञानहेतुत्वम् अनयोर्ज्ञानयोर्धर्मः स हेतुरिति गीयते। अनयोः साक्षात् और परोक्षयोः यः धर्मः तस्य नाम हेतुः। साक्षात् परोक्षे तत्साध्ये हेतुस्तन्मुखतो ह्यसौ अनयोर्ज्ञानयोर्धर्मः स हेतुः इति गीयते। साक्षात् परोक्षे तत्साध्ये हेतुस्तन्मुखतो ह्यसौ कर्मणां ज्ञानहेतुत्वम् साक्षात् परोक्षे तत्साध्य। अस्य हिंदी पठ्यताम् अस्य कश्चित् जो अपरोक्ष है वह हेतु माने, जो परोक्ष है वो हेतु है। इन दोनों प्रकारों के ज्ञान में धर्म को हेतु रूप कहा गया है। अर्थात धर्म हेतु है और ज्ञान हेतु मान है। उस साधन हेतु वो धर्म से साक्षात ज्ञान और परोक्ष ज्ञान साध्य है। साक्षात परोक्षे तत्साध्ये हेतुस्तन्मुखतो ह्यसौ। उन दोनों अस्यापि द्वे विधि कर्मणां द्वैराश्यम द्वैरात्म्यम द्वैरात्म्यम द्वैराश्यम द्वैराश्यम राश्यम द्वैराश्यम अस्यापि द्वे विधे दृष्टे तत्वशास्त्राब्धिपारगैः। अत्र धर्मः हेतु अपरोक्ष अत्र कर्म इति कुतस्मात् आपतितम्? कर्मणां ज्ञान हेतु कर्मणः साक्षात् परोक्षे तत्साध्ये हेतुस्तन्मुखतो कर्मणां ज्ञान हेतुत्वं तु उपरि लिखितं। हेतुमद्भावोऽयं द्वयोरपि निरूप्यते। द्वयोः साक्षात्कारस्य साक्षात्कारमयस्य ज्ञानस्य परोक्षज्ञानस्य हेतुभावः। हेतुमत् अपरोक्षं यत् परोक्षं हेतुरुच्यते। हेतुमत् परोक्षं ज्ञानम् अपरोक्षं तस्य हेतुः। अनयोर्ज्ञानयोर्धर्म स हेतुरिति गीयते। तो धर्म इति मन्ये कर्मपर्यायत्वेन अत्र प्रयुक्तम्। साक्षात् परोक्षे तत्साध्ये हेतुस्तन्मुखयो तन्मुखतो ह्यसौ असौ धर्मः साक्षात् परोक्षे तत्साध्ये हेतुः तन्मुखतः। अस्यापि द्वे विधे अस्य कर्मणां द्वैराश्यम् अस्यापि द्वे विधे इष्टे दृष्टे तत्वशास्त्राभिपारगैः साक्षात् आराधनात्मक परस्तु व्यवधानतः। एकः साक्षात् आराधनात्मकः एकः कर्मः यः व्यवधानतः। कर्म तत्र ज्ञाने व्यवधानत्वात् कर्म छिद्रेषु यत् ज्ञानं न भवति
अतएव अपरः कर्मः व्यवधानात्मकः। व्यवधानात्मक आराधनात्मकः कर्मः स्पष्टं, व्यवधानात्मकः कर्म किम्? विपरीत व्यवहितस्वरूपम् अपारं परं ब्रह्म शक्तिमत् परमेश्वरः। तो ब्रह्मार्पणे यत् आराधनात्मकः एकः कर्मः, साक्षात् कर्म आराधनात्मकः व्यवहित कर्म स्वरूपः। अत्र व्यवधानात्मकः तत्र अन्यथा कर्मणां ज्ञाने व्यवधानत्वं भवति। अत्र व्यवधानतः यत् प्रोक्तं तत् किमस्ति, तत्र कामनारहितं फलाभिसन्धिरहिता ईश्वरार्पण बुद्ध्या यत् क्रियते तस्य नाम व्यवधानात्मकः कर्म इति प्रोक्तम् अस्मिन् शास्त्रे। अपारं तत्पर ब्रह्म शक्तिमत् परमेश्वरः नारायण समाख्यातं नित्यं षाड्गुण्यमप्ययम्। षाड्गुण्यम् अपि अत्र पुनः यत् प्रोक्तं बल क्रिया ऐश्वर्य ज्ञान स्फूर्तिः ओजः तेषाम् अव्ययः। तो अपारं तत्परं ब्रह्म शक्तिमत् परमेश्वरः। अत्र शक्तिमत् परमेश्वरः नारायणः इति पदवाच्यः। शक्तिः यत्र महालक्ष्मी या पंचकृत्यान् करोति इति महालक्ष्म्याः पूर्वं प्रथमे द्वितीये वा अध्याये अस्याः उल्लेखः आसीत्। विभूतयस्तु तस्यैव ब्रह्माद्याः स्थावरान्तिमाः भावना त्रय सम्मिश्राः तत् सुदर्शन जृंभिताः यासा भूति पुरा शक्तिर्कोट्यंशेन उदिता मया ततश्चलेशात् ब्रह्माद्या विष्णु संकल्प जृंभिताः एतद् विभूति मुखतो यो ह्यकाम हतैः नरैः ब्रह्मार्पणेन क्रियते स धर्मो व्यवधानवान्। अत्र धर्मः और कर्म पर्यायत्वेन एव प्रयुक्तम्। एतद् विभूति मुखतः यो यकाम हतो नर साक्षात् आराधनात्मक योगादि विधो भगवती चित्तार्पणम यद् भवति और व्यवहितं भवति फलाभिसन्धिरहिता अकाम हतैर्नरैः एतद् विभूति मुखतः अर्थात विभूति प्राधान्येन यह विभूति मतः परमात्मनः भगवतः नारायणस्य यद् ब्रह्मार्पणेन क्रियते ब्रह्मार्पण बुद्ध्या ईश्वरार्पण बुद्ध्या यत् क्रियते स धर्मः व्यवधानवान्। तस्य धर्मस्य व्यवधानतः धर्म इति प्रोक्तम्। कर्मणां द्वैराश्यम्। तो कर्म धर्म पर्यायत्वेन एव अत्र स्वीकृतम्। अव्यवहित धर्म स्वरूपम् पठ्यताम्। विभूतिमत् परं ब्रह्म तदेव व्यवधानतः येन प्रीणयते योगी स साक्षात् धर्म इष्यते। व्यवधानतः यद्धर्मः तस्य व्याख्यानं जातम्। इदानीं यत् विभूतिमत् परं ब्रह्म अर्थात् नारायणाख्यं नारायणः तदेव अव्यवधानतः येन योगी प्रीणयते येन योगी इत्थं भूतं परं ब्रह्म प्रीणयते स साक्षात् धर्म इष्यते। किं एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवेर् अर्चैर्नरः सदा एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः। विभूतिमत् परं ब्रह्म तदैव अव्यवधानतः येन योगी प्रीणयते अर्थात प्रसादयति स साक्षात् धर्म इष्यते। पांचरात्रस्य अव्यवहित धर्मपरत्वम्। धर्मेषु धर्माणां कर्मणां वा अव्यवहित और साक्षात् आराधनात्मकः यत् धर्मस्य द्विधा भेदः वर्तते तत्र पांचरात्र आगमे कः धर्मः प्रोक्तः इति वीप्सायां सात्वतं शासनं सर्वं तस्यैतस्यावबोधकं तस्य नाम अव्यवहित धर्मस्य अव्यवहित धर्मस्य एव बोधकत्वं पांचरात्र आगमः।
ये सात्वत संहितायां केवलम अव्यवहित धर्मस्य एव शासनं तस्य उपदेशः वर्तते। शशिरस्कस्य वेदस्य व्यवहित धर्म परत्वम्। ये एकः पुरा यत् प्रोक्तम् आराधनात्मकः साक्षात् तन्मन्ये अव्यवधानता अव्यवहितं धर्मः। अव्यवहितं तो पांचरात्र आगमः अव्यवहितं धर्मम् आराधनात्मकं धर्मम् उपदिशति। और वेदः शशिरस्कस्य वेदस्य व्यवहित धर्म परत्वम्। वेदः व्यवहित धर्मम् उपदिशति, धर्ममादिशति। त्रैगुण्य विषया वेदा निस्त्रैगुण्यो भवार्जुन। निर्द्वंद्वो नित्य सत्वस्थो निर्योगक्षेम आत्मवान् इति गीतासु भगवदुक्तिः। यस्तु पूर्वस्त्रयी भागः परभागार्थता तावगतः अपरस्य सधर्मस्य निष्कामानां निरूपकः। अर्थात पूर्वत्रयी भागः परभागार्थता पूर्वः त्रयी भागः तत्र मन्ये त्रय्याः पूर्वभागः अर्थात कर्मोपास्ति भागः परभागार्थतां गतः। तत् परभागे तृतीये भागे चतुर्थे भागे पर्यवस्य अपरस्य सधर्मस्य निष्कामानां निरूपकः। तस्मिन् निष्काम धर्म एव तावत् निरूपितम् अस्ति वैदिकानां। यस्तु पूर्वत्रयी भागः परभागार्थतां गतः शशिरस्कस्य वेदस्य व्यवहित धर्म परत्वम्। व्यवहित धर्म ब्रह्मार्पण बुद्ध्या यद्धर्म क्रियते कुर्वन्नेवेह कर्माणि जिजीविषेत् शतं समाः एवं त्वयि नान्यथेतुस्ति न कर्म लिप्यते नरे। न कर्म एवं त्वयि नान्यथे इतः अन्यथा यत् सकाम बुद्ध्या और फलाभिसन्धि सहितं यत् कर्म क्रियते तेन लेपः भवति। किंतु यत् कर्तव्य बुद्ध्या ईश्वरार्पण बुद्ध्या भगवत्प्रसादनार्थं यत् क्रियते अर्थात अव्यवहितं व्यवहितं कर्म क्रियते तस्य किं भवति? तेन लेपः न भवति। परस्य धर्मस्य निष्कामानां धर्मणां निरूपकः। निष्काम धर्मः अपरः भागः उपनिषद ज्ञान कांडम श्रीचरणः अत्र त्रयी भागः इति वेद शब्दः वर्तते। त्रयी भागः अत्र त्रयो वेदः स्वीकर्तव्यं वर्तते। त्रयी यस्तु पूर्वत्रयी भागः अत्र मममते तु त्रय्याः वेदत्रय्याः त्रिकाण्डं त्रिकाण्डेषु कर्मपरः उपासनापरः यः भागः परभागार्थतां गतः तस्य परभागस्य ज्ञानकाण्डस्य बोधबलकत्वेनैव तत्र तेषां साधकत्वं भवति। हिन्द्यां किम् अनुदितम् अनेन कथम् अनुदितम्? पूर्व में जिस त्रयी भाग को कहा गया है वह पर भागार्थता को प्राप्त कर हाँ जी निष्कामों के व्यवधान युक्त अपर धर्म का निरूपक है। अच्छा नहीं तो यथावत अनुदितम् अक्षरशः व्हाट संस्कृत अग्रे पाशुपतस्य पशुपतेः पाशुपतस्यैक विभूति विषयक धर्म परत्वम्। इदानीं त्रयी पाशुपत सांख्य योग इत्यादीनां क्रमशः कीदृशः धर्मः व्यवहित धर्मः अव्यवहितः कर्म इत्यादि वा ये एकैकं कृत्वा अन्यदर्शनेषु सर्वासात्वत संहितायाः अव्यवहित धर्मस्य अव्यवहित धर्मः भवति साक्षात् आराधनात्मकः धर्मः भवति अव्यवहितः तस्य भुक्तः पाञ्चरात्रागमः। अस्माकं शिरः वेदशिरः भवति उपनिषदेव श्रुतिशिरः उपनिषदेव भवति। जी हाँ श्रुतिशिरः तो मया एवं अर्थः स्फुरति शशिरस्कन्दस्य वेदस्य शशिरस्कस्य अर्थात उपनिषद भागं वेदस्य व्यवहित धर्म परत्वम्।
यस्तु पूर्वत्रयी भागः त्रय्याः पूर्वः भागः कर्मोपास्ति परः तत् परभागार्थताङ्गताः परभागे उपनिषदर्थे तस्य यदि पर्यवसानं भवति तो अपरस्य धर्मस्य निष्कामानां निरूपकः अपरस्य धर्मस्य तस्मिन् यत् संहिता और आरण्यक ब्राह्मणारण्यक इत्यादिषु यः धर्मः प्रोक्तः तस्य निष्कामानां तत्र निष्काम धर्मेण ज्ञाने योग्यतां समाप्य संपाद्य ज्ञाने सकामेन तु ज्ञाने योग्यता न योत्पत्स्यति अतएव निष्काम धर्मः अपरभागस्य कर्मोपास्ति भाग ये तो शशिरस्क इति प्रोक्तम् श्रुतिशिरः प्रसिद्धम् उपनिषद पर्यायः पाशुपतस्य एकविभूति विषयक धर्म परत्वम् इदानीं पाशुपतादि धर्मेषु किं किं वर्तते तत् पठ्यताम् पाशुपतस्य धर्म एक पाशुपतस्य एक विभूति विषयक धर्म परत्वम् धर्म एक विभूतिस्थो मया पाशुपते स्मृतः उग्रव्रतैर्नरैः शश्वत् ब्रह्म प्रीत्यै स साध्यते एक विभूतिस्थः यत् पाशुपते मया अर्थात पाशुपत धर्मश्च मया यः अस्य विवेकः आसीत् आस्तिक नास्तिक षड्दर्शनी एकादश दर्शनानां कर्ता भगवान विश्वेश्वर एव तद्वत् यहापि आस्तिक यहापि पाशुपतादीनां सांख्ययोग इत्यादीनां कर्तृत्वं भगवतः अहिर्बुधनस्य एव रुद्रस्य एव मया पाशुपते मया एक विभूतिस्थः धर्मः स्मृतः तत्र उग्रव्रतैर्नरैः शश्वत् उग्र नाम येषां व्रताः भवन्ति पाशुपतानां तस्मात् पाशुपतं व्रतमेतत् पाशुपतं पशुपाश विमोक्षाय पाशुपतं व्रतं भवति अमंगलम अपि यत्र मंगलम भवति पाशुपत सूत्रे लिखितं पाशुपत योग सूत्रे अमंगलम अपि अत्र मंगलम भवति वैसे नग्नचर्या और अट्टहासः नृत्यम् इत्यादि तांडवादि एतेषाम् उग्रव्रताः भवन्ति तेभ्यः अपि ब्रह्मप्रीत्यै ससाध्यते शश्वत् ब्रह्म तेनापि ब्रह्म प्रीति ब्रह्मणः ब्रह्म प्रीणाति ब्रह्म भावः सांख्यस्य परोक्ष ज्ञान फलकत्वम् पाशुपत मतस्य अपि अत्र निरासः नास्ति मया पाशुपते स्मृतः उग्रव्रतैः नरैः शश्वत ब्रह्म प्रीत्यै स नाम स धर्मः एक विभूति धर्मः साध्यते पाशुपतस्य अपि अत्र सर्वेपि यो यो यां तनुं भक्तः श्रद्धयार्चितुमिच्छति तस्य तस्मिन्नेव अचलां श्रद्धां विदधाम्यहम् इति गीतोक्तिः यत्र भगवता अहिर्बुध्नेन प्रकारान्तरेण उपन्यस्तम् सांख्यस्य परोक्ष ज्ञान फलत्वं साक्षात् च व्यवधानात् च यत्तन मोक्षस्य साधनं परोक्षं तत्प्रसंख्यानं ज्ञानं सांख्येन च अत्र सांख्यशास्त्रम् अपि कापिलेयं सांख्यशास्त्रं भवति तत्पिता मया प्रोक्तं भगवतः कृता सांख्ये कृतान्ते प्रोक्तानि यत् सांख्यम् आसीत् तत् सांख्यशास्त्रम् इदानीं लुप्तप्राय तद् बहु आकरः आसीत् कति आसीत् षष्टितंत्र परिमितम् आसीत् तो तस्यैव अत्र अभिप्रायः परोक्षं च प्रसंख्यानं साक्षात् व्यवधानं च तन्मोक्षस्य साधनं सांख्यशास्त्रम् अपि साक्षात् और व्यवधानात् साक्षात् नाम यद् भगवदाराधना परत्वात् व्यवधानात् च यत् ईश्वरार्पण बुद्ध्या निष्काम कर्मणा तत् मोक्षस्य साधनं भवति व्यवधानं हि अत्र परंपरया यत् अन्यथा वेदान्ते यत् परंपरया समर्पकत्वं यदुच्यते तदैव अत्र व्यवधानं व्यवहितम् इति पदेन उच्यते वेदान्तानाम् अपरोक्ष ज्ञान फलत्वम्
सांख्यं प्रोक्तं, पाशुपतं प्रोक्तं, वैदिकधर्म प्रोक्तं। तत् सर्वेषामपि किम् अव्यवहित द्वारेण साक्षात् अपरोक्षे ज्ञाने पर्यवसेयत्वं, अपरोक्षे ज्ञाने अपरोक्षे ज्ञाने समर्पकत्वम् इति एतावता मीमांसितम्। इदानीं वेदान्तानाम् अपरोक्ष ज्ञान फलत्वम्। वेद अंतरंग समाद्यंग भक्ति श्रद्धा पुरस्करम तयन्ते ब्रह्म विज्ञानम अपरोक्षम विभाव्यते। ब्रह्म वेदांतानाम् उपनिषदानां वेदांत अत्र वेदांत इति पदेन किमपि प्रेतम् इति स्पष्टं नास्ति, किन्तु वेदान्तपदेन ब्रह्मसूत्रं, न्यायप्रस्थानं, श्रौतप्रस्थानं और स्मार्थप्रस्थानं, भगवद्गीता, इसे तीसरेणां ग्रहणं भवति, त्रयाणां ग्रहणं भवति। अंतरंग समाधि अंग भक्ति श्रद्धा श्रद्धानां गुरु वेदांत वेद विश्वासः भक्ति और अंतरंग ये शम दम उपरति तितिक्षा श्रद्धा समाधान मोक्षत्वं नित्यानित्य वस्तु विवेकः यह मूत्रार्थ फल भोग विराग वैराग्यम विवेक वैराग्यम समाधि षट संपत्ति पूर्वकम त्रय्यंतम उपनिषद वेदांत ब्रह्म विज्ञानम त्रय्यन्ते उपनिषद भावेन ब्रह्मणः यद् विज्ञानं ब्रह्मज्ञानं यद् भवति तत् अपरोक्षं विभाव्यते। परोक्षं तद् विभाव्यते इति पाठान्तरं समीचीनं नास्ति। अपरोक्षं विभाव्यते। अपरोक्षं भवति यतोहि ब्रह्मणः निरूपणे साक्षात् किं कूटस्थ और लक्षणया कूटस्थ लक्षणया स्वरूप लक्षणया वा ब्रह्मणा निरूपणं न शक्यते। शास्त्रीयेणैव वाक्येन समूलस्य अज्ञानस्य निवृत्तेः इति प्रोक्तम्। तो शास्त्रीयेण अर्थात् उपनिषद् वाक्यैरेव ज्ञानं निवर्तते और तेन अपरोक्षं ज्ञानं भवति। अस्ति ब्रह्म इति परोक्षं ज्ञानं भवति, अहमेव ब्रह्म अस्मि इति भवति अपरोक्षं ज्ञानं। तो अपरोक्षं ज्ञानं केवलं त्रय्यन्तैः अर्थात् उपनिषद्वाक्यैः ब्रह्म विज्ञानं विभाव्यते। वेदान्तानाम् अपरोक्ष ज्ञान फलत्वम्। पाशुपतेः तेभ्यः केवलं व्रत इत्यादिभिः परमेश्वरस्य उग्रव्रतादिभिः अघोरपन्थानमपि स्वीकृतं स्वीकरणीयं वा अर्थ? अघोरपन्थः ये शब्दार्था अनभिज्ञाः सन्ति तेषां अघोरेभ्यो भगवतः अघोरः नाम भवति न घोरः अर्थात सौम्यः। पाशुपत ब्रह्मोपनिषदि अघोरः भवति जलमूर्तिः। पाशुपत ब्रह्म रीत्या उपनिषद ब्रह्म रीत्या पाशुपत उपनिषद रीत्या अघोरम सलिलं चांद्रम अतीव सौम्यम। प्रायशः जना एवं विधा भ्रांता सन्ति यथा अघोर इति पदेन अवघड़ अवघटा ये यथा अवस्थाः भवन्ति योगेषु योगशास्त्रे परिचयः घटावस्था परिचयावस्था तत् येषां घटावस्था सम्यक् न भवति। तो यमनियमादि वैकल्यात् केनचित् प्रतिबन्धेन इमे यथा योगिनः भवन्ति दीक्षिताः अभिषिक्ताः योगिनः तद्वत् इमे न भवन्ति। ये अवघटा इति अवघटा एव प्राकृतभाषायाम् अवघड इति नामधेयः। अघोरस्तु भवति शिवस्य सौम्यमूर्ति। याते रुद्र शिवा तनुः याते रुद्र शिवा तनु रघोरा पापदाशिनी तया नस्तन्वा शन्तमया तया नः तया तन्वा शन्तमया तन्वा गिरिशन्ता अविचाकशीः। अस्य अत्रापि अस्य शाङ्करभाष्यम् अपि वर्तते। अस्य शाङ्करभाष्यं वर्तते याते रुद्र शिवा तनुः। अस्य अर्थः हे रुद्र
हे याते रुद्र शिवा तनु अघोरा, हे रुद्र याते तव इषुः शिवतमा शांततमा बभूव, पूर्वं पापिष्ठे मयि घोरुरूपासति, पुरा घोरुरूपा आसीत्, इदानीं नमस्कारेण शान्तरूपा जाता इत्यर्थः। एवं यच्छते धनुः शिवं याति इषुः शान्तरूपा बभूव, एवं यच्छते धनुः शिवं शान्तरूपं बभूव, याच तव शरव्या शिवा बभूव, शरव्ये हिंसा हेतु रायुध विशेषः अवसृष्टा परापत शरव्ये ब्रह्म संशिते इति अग्रे को वर्तते अप्रतिरथ सूक्ते। याते रुद्रशिवा तनुः अघोरा पापकाशिनी, हे रुद्र ये ते तव या तनुः प्रसिद्धा, श्रूयते हि तस्य एते तनुर्वा अघोरा अन्या शिवा अन्या इति। महाभारतेऽपि द्वे तनु शिवस्य, तस्य देवस्य देवज्ञा ब्राह्मणा विदुः घोरा च अन्या शिवा च अन्या, ते चैव शतधा पुनरिति। सा तनुः कीदृशी? अघोरा, आयुधैः अकारण भयंकरी घोरा। या आयुधादिभिः उद्यता या विनैव कारणं जनान् भीषयति, सा तनु नाम शरीरं, सा तनु घोरा, सा न भवति इत्यघोरा अर्थात सौम्या, न केवलं भयंकरत्वा भावमात्रवती किंतु शिवा शिवंकरी सुखप्रदा। याते रुद्रशिवा तनुरघोरा पापकाशिनी, तया नस्तनुवा शन्तमया गिरिशन्ताभिचाकशी। न केवलं भयंकरत्वा, न केवलं सांसारिक सुखमात्र प्रदा किंतु परम पुरुषार्थ भूत मोक्ष हेतु ज्ञान प्रदा अपि इत्याह। अपापकाशिनी, अपाप शब्देन पाप विरोधी ब्रह्मात्म ज्ञानम् उच्यते। तद्यथे शीकातुलमग्नौ प्लुतं प्रदूयत एव गंहवास्य सर्वे पाप्मा प्रदूयन्त इति श्रुतेः। ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा इति स्मृतिः। अपापस्य काशिनी प्रकाशयित्री ज्ञानप्रदा इति यावत् ईदृश्या मूर्त्या एवं विधया यातव तनुः अस्ति, तया शन्तमया निरतिशय सुखरूपया तनुवा नो अस्मान् अभिचाकषीः अभितः सर्वतः प्रकाशयुतान् कुरु। सर्वदा जनेभ्यः सर्वदा विपरीतं भाव्यते। अघोरा नाम अकारण आयुधादिभिः या भीषण परा तद व्यतिरिक्ता सौम्या। ते अघोरा वयम् अघोरपन्थिनः इति ब्रुवाणाः शब्दार्थं न जानन्ति सम्यक्, किन्तु उग्रव्रतैर्नरैः शाश्वत ब्रह्मप्रीत्यै स साध्यते। स पाशुपतव्रतं तस्मात् पाशुपतव्रतम् एतत् पशुपाश विमोक्षाय। उग्रम नाम ये केवलम ये अत्र उग्रम भवति के भगवत् परितोषाय प्रायः उग्रम भवति तत्र एकनिष्ठता इति साधनके तदपि उग्रमेव वर्तते। नहीं, किन्तु तत्र अहिर्बुद्धः भगवान् कथयति मया पाशुपदे स्मृतः एक विभूतिस्थो धर्मः मया पाशुपदे स्मृतः, अर्थात मया एव पाशुपदमतस्य प्रणेतृत्वम् अपि मम एव। तत्र अधिकारिभेदेन केचन तमस्विनः भवन्ति, केचन केवलं रुद्राभिषेकं कुर्वन्ति भावपूर्वं मन्त्रजपादिकं कुर्वन्ति, व्रतोपासनां कुर्वन्ति, केचन दक्षिणेऽपि केचन एकः ते भवन्ति किं कण्टकैः स्वशरीरं जिह्वामपि वह्नौ अहङ्काराणाम् उपरि चलन्ति, नृत्यं कुर्वन्ति, तत्सर्वम् उग्रव्रतम्। उग्रव्रतैः शाश्वत ब्रह्मप्रीत्यै स साध्यते।
अंबिकाया प्रीत्या ते कुर्वन्ति परमाम्बिका। तत्र एभ्यः उग्रं व्रतं कृतं निजगात्रसृगुक्षितम् अरणां चक्रतुस्तस्य किं वर्तते दिवाकर महाभाग? जी जी स्वामी शरण। ददतुस्ते बलिं तौ तौ तु निज गात्र सृगुक्षितम् निजगात्रेभ्यः रुद्रं निस्सार्य तस्मिन् तेन अभ्युक्ष्य भगवत्यै समर्पयन्ति स्म। जी ब्राह्मणानां कृते नास्ति, अन्यवर्णानां कृते वर्तते। तच्च मया एव प्रणीतम् इति भगवान् अहिर्वज्ञः कथयति। सांख्येऽपि परोक्षं ज्ञानं फलं, वेदान्तानाम् अपरोक्ष ज्ञानं फलं। सांख्ये परोक्ष ज्ञानं फलं भवति, वेदान्ते अपरोक्ष ज्ञानं फलं भवति। योगे किं भवति? अपरोक्ष ज्ञानांग यमादि परत्वम्। तत्र वेदान्तेऽपि साक्षात् अपरोक्ष ज्ञानं न भवति। विवेक वैराग्य पूर्वकं क्षमादि अनवितस्य गुरोपसमन पूर्वकं शास्त्रीयेण महावाक्येनैव तस्य अपरोक्ष ज्ञानं भवति। तो तावत् किं करणीयं? विक्षिप्त चित्तस्य ज्ञानाधिकारः नास्ति, अतएव योगस्य अनुष्ठानं क्रियते। योगस्य अपरोक्ष ज्ञानांग यमादि परत्वम्। यमनियमादीनां पालनपूर्वकं तस्य ज्ञाने योग्यता उत्पत्स्यति, अतएव योगस्यपि परंपरया समर्पकत्वम्। बहिरंगान्तरंगाख्य यमाद्यंगकलापवान् चित्तवृत्ति निरोधात्मा योगो योगानुशासने। तो अस्मिन् योगानुशासने, योगानुशासनम् अत्र पुनः पातंजलोक्तम् अत्र न क्वापि उल्लिखितम्। मन्ये ये अस्य आयुर्वेदसंहिता एव महर्षि पतंजलेः पूर्ववर्ती वर्तते। यद्वा ब्रह्मणा यत् योगशास्त्रं प्रोक्तं तस्मिन् रीत्ये बहिरंग अंतराख्यम यमाद्यंग कलापन। बहिरंग योगा भवति यम नियमासन प्राणायाम प्रत्याहार। अंतरंगम भवति धारणा ध्यान समाधि। बहिरंगाः चत्वारः, अंतरंगा यमादि अंगकलापवान् चित्तवृत्ति निरोधात्मा यः योगः भवति योगानुशासने। तस्य शाश्वतभ्यास वैराग्य परेश प्रणिधानतः। अभ्यास वैराग्य अभ्यास वैराग्याभ्यम तन्निरोधः यत् प्रोक्तम्। अभ्यासेन वैराग्येन शाश्वत दृढ़भूमि इत्यादिषु परेश प्रणिधानतः ईश्वर प्रणिधानात् तपस्वाध्याय ईश्वर प्रणिधानानि क्रिया योगा इति पतंजलि योग सूत्रे लिखितं। तद्वत् किं लिखितं? सांख्य सिद्ध शुद्धापवर्गदः। अपवर्गदः साक्षात्कारावभास सांख्य सिद्ध शुद्धापवर्गदः। अत्र छन्दोभङ्गः अपि वर्तते और श्लोकः अपि मन्ये समीचीनं नास्ति। ईश्वर प्रणिधानतः यत् साक्षात्कारः भवति तेन सांख्य सिद्धान्तस्य साक्षात्कारः भवति और तदनन्तरं शुद्धापवर्गदः अर्थात वेदान्तानां यत् अपरोक्ष ज्ञान फलं भवति तस्मिन् योग्यता उत्पद्यते। हिन्द्यां 28तमः श्लोकः कथम् अनुदितम्? बहिरंग एवं अंतरंग कहे जाने वाले यम नियमादि अंगों वाले जिस चित्त वृत्ति निरोधात्मक योग का योगानुशासन में उपदेश किया गया है वह निरंतर अभ्यास वैराग्य एवं परमात्मा में प्रणिधान करने से परब्रह्म के साक्षात का अवभास कराने वाला है और सिद्धि प्रदान करने वाला तथा शुद्ध अवभासाख्य। अत्र अनुस्वारः नास्ति। साक्षात्कार अवभासाख्य। ये सिद्ध शुद्धापवर्गः किं? साक्षात्कार अवभासाख्य। साक्षात्कारः यस्य साक्षात्कार रूपी अवभासः यस्य नाम अवभास नाम सिद्ध शुद्ध अपवर्गदः तत् भवति योगः। रात्रिरेवम् इति कालिदास अपि रात्रिरेवम् इति अनुस्वारेण अत्र
गुण प्रधान भाव, ये सांख्य मम पुस्तके उपरि सांख्य अनुस्वार एव वर्तते, तेन अर्थविभ्रमा जायते। गुण प्रधान भावेन सर्वत्र सर्वोपदेशः। यथोक्त तत्व विज्ञानम नाना हेतु विधान्वितम धर्मो बहुविधश्चेति सर्वं सर्वे निरूप्यते। तो अत्र प्रतिपाद्ये और नाना हेतु विध अन्विताः धर्मः बहुविधाः अनेक प्रकारैः सर्वैः पाशुपदादि सांख्य त्रयी सांख्यं योगः पशुपतिमतं वैष्णवमिति इत्यादि रीत्या सर्वैः स एव धर्मः निरूपितम्। इतः प्रवृत्ते लोकानां किमर्थम् अनुदितं, यतो हि लोकानां तनूकाराय पाप्मनां लघुता स्यात्, ह्रासः स्यात्, और प्रवृत्तेः हिते धर्मे पुण्ये वा लोकानां प्रवृत्तिः स्यात्। रागद्वेषप्रयुक्तानाम् आयुर्वेदोपदेशवत्। यथा पाप्मनां रागद्वेषप्रयुक्तानां, रागद्वेषप्रवृत्तानां कथं, ये राग द्वेष काम एष क्रोध एष रजोगुण समुद्भव महाशनो महापाप्मा विध्येनम यह वैरिण। रागः काम पर्यायः, द्वेषः क्रोध पर्यायः। तो पाप्मनां राग द्वेष प्रयुक्तानां पाप्मनां आयुर्वेदोपदेशवत्। आयुर्वेद यथा आयुर्वेदे तत् कफवात पित्तादि जन्यानां दोषानां प्रशमनाय तत्तत् औषध सेवनं विधीयते, तद्वदेव शास्त्राणामपि लोकानां हितार्थम और पाप्मनां तनुकरणार्थम एतेषां प्रवृत्तिर्भवति। नानारूपफलावाप्त्यै नानानियमभेदिताः शास्त्रैर्धर्मा विधीयन्ते नानारूपाधियस्तथा। तो ये धर्मस्य नानात्वे फलं किम्, एकैव शास्त्रं कथं नास्ति, तेन शास्त्रे यत् प्रोक्तं तमेव सर्वे मानवाः किमर्थं नाचरन्ति। तत्र नानारूपाधियस्तथा, बहुविधाधिकारभेदेन बहुविधा बुद्धयः सन्ति, और जनैः सर्वोऽपि जनाः मोक्षाय न यतमानाः, मोक्षं न इच्छति हृदयतः। अतएव नानारूपफलावाप्त्यै नानानियमभेदिता, बहुविध प्रकाराः नियमाः सन्ति, बहुविधाः फलाभिसन्धिर्वर्तते। अतएव शास्त्रैः नानारूपा धर्माः उपदिश्यन्ते। एकैव धर्मः सर्वेषां कृते शास्त्रे न प्रोक्तम्। कस्य कृते किं कार्यं किं न कार्यम् इति शास्त्र गुरुमुखादेव ज्ञातव्यं। गुरवः भवन्ति शास्त्रस्य तात्पर्य निश्चेतारः। लौकिक पुरुषार्थद्वयो उपक्षेपः। पठ्यताम्। तदित्थं सविशेषन्ते पुमर्थद्वयमीरितम् अथान्यलौकिकं शास्त्रैः पुमर्थद्वयमीरितम् अर्थकामो तयोः कामः स्मृतो वैषयिकेरितः अर्थो गो भू हिरण्यादि प्रेक्षोत्थान फलात्मकः। लौकिक पुरुषार्थः द्विविधा वर्तते, अन्यथा तु चतुर्विधः पुरुषार्थः। किन्तु द्विविधः लौकिकः पुरुषार्थः और द्विविधश्च पारमार्थिकः पुरुषार्थः, अलौकिकः पुरुषार्थः। लौकिकः प्रसिद्धं काम अर्थकामौ लौकिकौ। तदित्थं सविशेषं ते पुमर्थद्वयमीरितम् अथान्यत् लौकिकं शास्त्रे पुमर्थद्वयमीरितम्। तत्र लौकिके शास्त्रे भवन्ति ये भाति च तपति च यशसा पूर्णा प्रवृत्तिनी श्री भवति। ये यस्य फलं यत् प्रोक्तं तत् धर्म अर्थस्य कामस्य अर्थकामौ तयो काम स्मृतो वैषयिकैरित। विषयिकः काम सृक्चन्दन वनितादि विषयेन्द्रिय सन्निकर्षजन्यं यत् सौख्यं भवति तत् कामः। अर्थः गोभू हिरण्यादि प्रेक्षोत्थान फलात्मकम्। गोभू हिरण्य इत्यादीनां प्रेक्षा उत्थान तस्य फलात्मकम् अर्थपुरुषार्थः भवति। तो अर्थकामौ लौकिकौ। त्रिवर्गस्य मिथा साध्य साधन भाव विवेकः। अर्थो धर्मस्य कामस्य तस्यार्थस्यापि साधनं
धर्मो धर्मस्य कामस्य तथार्थस्यापि साधनं, कामो धर्मस्य कामस्य तथार्थस्यापि साधनं, अर्थश्च कामश्च सर्वत्र व्यभिचारेण साधनं, धर्मः सर्वस्य साध्यस्य नियमेनैव साधनं, तदेतत् त्रिदयं प्रोक्तं त्रिवर्ग इति पंडितैः। धर्म अर्थः धर्मस्य, अर्थे सत्येव धर्मस्य आचरणं भवति, अर्थे सत्येव विषयो भोगः भवति। अर्थः धर्मस्यापि साधकः कामस्यापि साधक साधनं, तथा तथार्थस्यापि साधनं, अर्थस्य साधनं, अर्थेन अर्थः अविवृद्ध्यते, इन्वेस्टमेंट इति नामधेयः क्रियते। तो अर्थः धर्मस्यापि साधनं कामस्यापि साधनं अर्थस्यापि साधनं। एवं धर्मः धर्मस्य साधनं, धर्मस्य आचरणे धर्मः अविवर्धते तेन भूय एव धर्मे मतिर्भवति। अदत्तदानस्य भवेत् दरिद्रं, दारिद्र्यभावात् च करोति पापम्। तो ये दानादि धर्मेण धर्मं भवति, तेन धर्मस्य अधिकं धर्मस्य अभिवृद्धिर्भवति। यथा दारिद्र्यादिभिः अधर्मः भवति, अधर्मेण पुनः दारिद्र्यं भवति, तर्हि धर्मेण पुण्यं भवति, पुण्येन अधिकं धर्मः भवति, धर्मे रुचिः भवति। धर्मेण कामः, धर्मेण पुण्यं भवति, पुण्येन स्वर्गादिकैकं च कामः का विषयो भोगा प्राप्यते। तथार्थस्यापि साधनं, धर्मः अर्थस्यापि साधनं कामस्यापि साधनं अर्थस्यापि, अर्थात एकैकः पुरुषार्थः स्वस्य और इतरेषां द्वयोरपि, इतरयोः द्वयोरपि साधनं भवति। स्पष्टम्? कामो धर्मस्य कामस्य तथार्थस्यापि साधनं, कामः धर्मस्यापि साधनं। यदि कामेन धर्मकामः न स्यात्, जिज्ञासा न स्यात्, चिकीर्षा न स्यात्, बुभुत्सा न स्यात्, कामना इच्छा शक्तिः प्रेरितः एव धर्मे प्ररोच्यते। तो एवं कामः कामस्यापि और अर्थस्यापि साधनम्, अर्थः कामश्च सर्वत्र व्यभिचारेण साधनम्। अर्थः कामश्च इति प्रत्येक, अर्थः कामः सर्वत्र साधनं, धर्मः सर्वस्य साध्यस्य नियमेनैव साधनं, तदेतत् त्रितयं प्रोक्तं त्रिवर्ग इति पंडिते। अतएव धर्म अर्थ काम इति त्रिसॄणां पंडितैः त्रिवर्ग इति त्रैवर्गं त्रैवर्ग फलप्रदाः इति क्वचित् एतेषां पृथक् मोक्षस्य अन्यत् और धर्मार्थ कामानाम् अन्यत्र एभ्यः गणना क्रियते। मनु इत्यस्मिन् कामपुरुषार्थस्य अपि महत्त्वं वर्तते। मोक्षस्य सर्वदा साध्यत्वमेव, मोक्षस्य साध्य एव इति, मोक्षश्च साध्य एव इति पुरुषार्थ चतुष्टयम्। यदि कामः अर्थस्य नास्ति भवति, नास्ति अमृतत्व मोक्षस्य नाशास्ति वित्तेन, धर्मेण अर्थेन अर्थः प्राप्यते, धर्मः प्राप्यते, कामः प्राप्यते, किन्तु मोक्षः नहीं प्राप्यते वा? अर्थेन मोक्षः न भवति। तद्वत् धर्मेण अपि धर्मः प्राप्यते, धर्मस्य भूयः धर्मस्य विवृत्तिर्भवति, कामः प्राप्यते पुण्यफलत्वेन, और धर्मेण अर्थः प्राप्यते, जननं भवति, पुण्यफलं प्राप्तये तो मोक्षः तत्र न भवति, पुण्यक्षयमपि अर्थेन अपि न भवति, अर्थेन अपि मोक्षः न भवति, कामेन अपि न भवति, धर्मेण अपि न भवति। मोक्षश्च साध्य एव इति पुरुषार्थ चतुष्टयम्। एतावता त्रैवर्गम्। त्रैवर्ग साधनं यद् भवति, एकः श्रीचक्रे त्रैवर्ग साधन चक्रं भवति। भूरस्यन्ते रेखा वलयत्रयं भवति, तस्य नाम त्रैवर्ग साधन चक्रम्। तत्र धर्मार्थ काम इति इत्यादिषु ये पर्यवसिताः तेषां षोडशारष्टार इति ऊर्ध्वचक्रेषु तेषां प्रवेशः न भवति। अर्थकामयोः प्रमाण निरूपणं दण्डिनीति सवार्ता सोपवेद चतुष्टया प्रमाणत्वेन निर्विष्टाः पंडितैरर्थकामयोः। पठ्यताम्। अस्य हिंदी पठ्यते। हिंदी
मोक्ष साध्य है, वह किसी का साधन नहीं होता। यहाँ तक पुरुषार्थ चतुष्टय का वर्णन किया गया। पंडितों ने अर्थ और काम के विषय में दंड नीति और वार्ता के जीवन साधन के सहित 4 उपवेदों वास्तुवेद, धनुर्वेद, गांधर्ववेद और आयुर्वेद को प्रमाणत्वेन निर्दिष्ट किया है। तत्र उपवेद इति पदे कति षड् उपवेदानां वर्णनम् अस्ति। उपवेदः तत्र जिज्ञासादि इतिहास पुराणेतिहासयोरपि उपवेदे अन्तर्भावः। तत्र प्रोक्तम् इतिहासपुराणाख्य उपवेद अग्रे वक्ष्यति। उपवेद चतुष्टयः और इतिहास पुराणयो उपहास पुराणम् आरभ्य आहत्य उपवेदो यस्मृतः षडोपवेदाः सन्ति। इतिहास पुराणाख्य उपवेदो हि अस्मृतः साहाय्यभावं शास्त्राणां तत्त्वज्ञाने व्रजत्यसौ इति ते लेशतः प्रोक्ता पुरुषार्थ चतुष्टयी। एतत् पुरुषार्थ चतुष्टयी इति इदानीं प्रमाणस्य प्रमाणार्थ निरूपण अवसरे अर्थः नाम प्रमाणेन किम् अभिप्रेतं किं साध्यते तत्र शास्त्र प्रमाणेन किं साध्यते तस्य वर्णनावसरे मोक्षस्य सर्वाधिकत्वम् एतावता प्रतिपादितम्। श्रीचरणः तत्र उपवेदादिक प्रसंगे इतिहास पुराण इति एक एव उपवेदः इति स्वीकृतः। पंच उपवेदः इति पुराणाख्य उभयोः एक एव उपवेदः इति एक एव उपवेदः। ये पुरा विगत अध्याये 12 में किं लिखितं? 12 इतिहास पुराणाख्य उपवेद प्रकीर्तितः धनुर्वेदो गांधर्वश्च तथा मुने आयुर्वेदश्च पंचैत उपवेदा प्रकीर्तितः। आयुर्वेद पंच इतिहास पुराणयोः एक एव उपवेदः इति गणना भवति। पंच उपवेद पंचकम् सहायभावं शास्त्राणां तत्त्वज्ञाने व्रजत्यसौ। अच्छा, धर्मादीनाम् अंतरंग साधनानि। अंतरंगममुष्यास्तु साधनं शृणु नारद, निर्व्याजा निरुपस्कार दया धर्मस्य साधनं, हेतुरुत्थानमर्थस्य देशकालोपपादितं, हेतुकामस्य संकल्पो निर्व्याजो निरुपस्कृतः, हेतुस्तु सर्वसन्न्यासो मोक्षे ज्ञानपुरस्कृतः। धर्मादीनाम् अंतरंग साधनानि। अंतरंगम ममुष्यातु साधनं निर्व्याज निरुपस्कार दया धर्मस्य साधनं। निर्व्याजा हेतुरहिता, निरुपस्कारा उपस्कराः अन्यत् साहाय्यं विना एकलः साहाय्येन धर्मस्य साधनं दया। धर्मस्य साधनं दया और हेतुः अर्थस्य देशकालोपपादितम् अर्थस्य हेतुः उत्थानम्। उत्थास्य हिन्द्यां किं लिखितम्? उत्थानम् दया की जाए। धर्म एवं पुरुषार्थ अर्थ का साधन है तो उन्नति है जो देश और काल पर आधारित है। देश कालोपपादितम् उत्थानम् अर्थस्य साधनम् एवं अन्वयः स्यात्। कामस्य हेतुः संकल्पः, पुनः निर्व्याजः निरुपस्कृतः। निर्व्याज निरुपस्कृतः इति पदस्य अर्थः हिन्द्यां किं कृतम्? निर्व्याज और अपेक्षा रहित संकल्प काम का हेतु है। निरुपस्कृतः निरपेक्षः निर्व्याजः संकल्पः कामस्य हेतुः। कामजानामि ते मूलं संकल्पात् किल जायसे इति श्रीमद्भागवते प्रोक्तम्। संकल्पः हेतुस्तु सर्वसन्न्यासो मोक्षे ज्ञान पुरस्कृतः। मोक्षे ज्ञानपूर्वकं मोक्षे हेतुः किं? सर्वसन्न्यासः। सर्वकर्मसन्न्यासपूर्वकं ज्ञाननिष्ठया अवस्थानम् एव मोक्षस्य हेतुः।
तेषामेव बहि अंतरंग साधनानि बहि साधनानि न्यायं धर्मादिधर्मस्य बहिस्साधनमुच्यते। बहिस्साधनमर्थस्य तन्त्रावापादिचिन्तनं कामे पाणिग्रहायुक्तं बहिरंगं विचक्षणैः निष्कामधर्मकृत्यादि बहिर्मोक्षस्य साधनं विजृम्भितमिदं भूतेः पुरुषार्थचतुष्टयं संकल्पो वैष्णवस्तस्य विजृम्भा हेतुरुच्यते। तो एतावता एकचत्वारिंशत् श्लोकपर्यन्तम् अंतरंग साधनानां निरूपणम् अस्य धर्म अर्थ कामादीनाम् अंतरंग साधनानि कानि बहि साधनानि न्यायं धर्मादिधर्मस्य बहि साधनम् उच्यते। धर्मादि न्यायः न्यायं यस्य यस्मिन् वर्णे आश्रमे वा यत्किमपि न्याय्यं स्यात् तत् धर्मस्य बहि साधनम् अर्थस्य बहि साधनं तन्त्रावापादिचिन्तनम् अस्य हिन्द्यां किमस्ति? पाणिग्रहण आवापादि न्याय एवं धर्म तो धर्म के बहिरंग साधन है। तंत्र एवं आवापादि चिंतन आवापादि एव लिखितम्। अर्थस्य बहिः साधनम् अर्थस्य तंत्रम् आवापादि पाद पर्यंतम पूर्ण चिंतनम तंत्रावापादि चिंतनम् आपाद अर्थस्य वणिक् ये तंत्र यथा अर्धवृद्धि स्यात् वापः बीजवपनम् बीजवचनम आवापादि तंत्रावापादिचिन्तनं तत्र कर्षणादि यत् किमपि अर्थलाभः यथा स्यात् तत्सर्वं अर्थपुरुषार्थस्य बहिरंग साधनम्। कामे पाणिग्रहादि युक्तं पाणिग्रह इत्यादिभिः युक्तं यत् बहिरंगं साधनं स्त्री प्रसंग उपयोगी यत् किमपि स्यात् तत् बहिरंग साधनं कामपुरुषार्थस्य। निष्काम धर्मकृत्यादि बहिर्मोक्षस्य साधनं। निष्काम धर्मस्य अनुष्ठानम् अंतःकरण शुद्धिः इत्यादि रीत्या मोक्षस्य बहिरंगं साधनं। बहिर्मोक्षस्य साधनम् अस्य अन्वयः एवं स्यात् बहिः साधनं मोक्षस्य बहिः साधनं निष्काम धर्मकृत्यादि विजृंभितमिदं भूतेः पुरुषार्थ चतुष्टयं संकल्पो वैष्णवस्तस्य विजृंभा हेतुरुच्यते। तो वैष्णव संकल्पः सुदर्शनात् भगवतः सकाशात् ये विभूतिः पुरुषार्थ चतुष्टयं विजृंभितं विनिर्गतं संकल्पो वैष्णवस्तस्य विजृंभा हेतुरुच्यते। तस्य विजृंभणस्य हेतुः विष्णोः संकल्पः अर्थात् विष्णोः संकल्प सुदर्शनम् अध्यायार्थोपसंहारः इति ते सकला प्रोक्ता प्रमाणार्थ गतिः परा ससाधना सप्रकारा किं भूय श्रोतुमिच्छति। प्रमाणार्थः प्रमाणेन किं प्राप्यते तत् प्रमाणार्थः तस्य या गतिः साधन प्रकार इत्यादिकं सर्वं मया प्रोक्तम् इति कथयत् पृच्छति ऐर्बुध्नः भगवान् किं भूय श्रोतुमिच्छति इति। त्रयोदशः चतुर्दशे मोक्षस्वरूपः तत् श्वः अध्येष्यामः। ओम सशंखचक्रं सकिरीटकुण्डलं सहारवक्षस्थलकौस्तुभस्त्रियं सपीतवस्त्रं सरसीरुहेक्षणं नमामि विष्णुं शिरसा चतुर्भुजं नेत्रतन्त्रम् स्फटिकरजतवर्णम् ॐ धवलनलिनराजतचन्द्रमध्ये निषण्णं करधृतवरपाशं साभयं साङ्कुशं च अमृतवभुषमिन्दुक्षीरवर्णं त्रिनेत्रं प्रणमतसुरवन्द्यं मंशुसम्पादयन्तं स्वगर्गलितमुद्रावेदपाशाक्षमालां स्फटिकरजतमुक्ता गौरमीशं नमामि।
मंक्षु संवादयन्तं गलदमृतरसार्द्रं चन्द्रभग्न्यर्घनेत्रं स्वकरकलितमुद्रा वीतपाशाक्षमालां स्फटिकरजतमुक्ता गौरमीशं नमामि। द्वारेशा नवरन्ध्रगा हृदयगो वास्तुर्गणेशो मनः शब्दाद्या गुरवः समीरदशकम् त्वाधारशक्त्यात्मकं चिद्देवोऽथ विमर्शशक्तिसहितः षाड्गुण्यमङ्गावलिः लोकेशः करणानि यस्य महिमा तं नेत्रनाथं स्तुमः। तं नेत्रनाथं स्तुमः। सप्तमोऽधिकारः सप्तमोऽधिकारः खेचरी मुद्रया पूर्य सत्यन्तं तत्र सर्वतः। 37 श्लोक मूलं पठ्यताम्। मूलं खेचरी मुद्रया पूर्य सत्यन्तं तत्र सर्वतः यावच्च नोदितश्चन्द्रस्तावत् सूक्ष्मं निरञ्जनं भावग्राह्यम् असिन्धब्धं सर्वावस्थोज्झितं परं व्यापकं पदमेशानम् अनौपम्यमनामयं भवन्ति योगिनस्तस्तु तदारूढो वरानने। इदानीं पर इति स्वरूपस्य वर्णनं क्रियते। एकः श्लोकः सप्तमः अधिकारः 37 खेचरी मुद्रा। खेचरी मुद्रायाः तन्त्रालोके 32तमे आह्निके अस्माभिः अस्य सम्यक् अध्ययनं क्रियते, किन्तु अनेन अत्र प्रायशः ये स्वच्छन्दतन्त्ररीत्या एव तत्र प्रतिपादितम् अस्ति। श्लोकसङ्ख्या किमस्ति? श्लोकसङ्ख्या 37 श्लोक एव अत्र नास्ति। अच्छा, ओ 37। एवं परमशिवात् शक्तिः स्वयं प्रवर्तते, तेन इच्छामात्रनिर्दिष्टा एका सा भावभेदेन तस्य भेदेन संस्थिता। ये परम शिव भेद व्याप्तिम् अनुवदन् शक्तेरवरोह क्रमेण व्याप्तिम् आदेष्टुम् उपक्रमते। एवं भूत्वा समं सर्वं निष्पन्दं सर्वदोदितं ततः प्रवर्तते शक्तिर्लक्ष्यहीना निरामय इच्छामात्र विनिर्दिष्टा ज्ञानरूपा क्रियात्मिका एका सा भावभेदेन तस्य भेदेन संस्थिता खेचरी मुद्रया पूर्णं शक्यन्तं तत्र सर्वतः। एवं अत्र किम् अस्म अवरोहक्रमेण शक्त्याः सर्वव्यापकत्वं प्रतिपादितम् अस्ति। भूत्वा इति अत्यन्त भावित णिजर्थः, अति अंतरभावित णिजर्थः। भूत्वा एवं भूत्वा समं सर्वं, ये स्वयं भवति अंतर्भावित समं सर्वं निष्पन्दं सर्वतोदितं तेन सर्वं समनान्तम् एवं द्वादशान्त आरोहणेन समं समरसं निष्पन्दं प्रशान्तकल्लोलं सर्वदोदितं प्राप्त परचित प्रकाशैक्यं भावयित्वा संपाद्य तत एव द्वादशान्तधामनो लक्ष्यहीना परस्परत्तात्मनि निष्क्रांत आमयो लक्ष्यहीना तत्र लक्ष्यांतर अंतराभावात् परस्परतात्मा निष्क्रांत आमयो महामाया। अत्र महामाया इति शब्दस्य व्युत्पत्तिः ये किञ्चित् विचारणीयम्। आमयो निष्क्रांत आमयः, आमयः व्याधयः,
महामाया यस्य तादृशी महामायादि उल्लासिका पराशक्ति परस्फुरतात्मा निष्क्रांत आमयः महामाया अमाया तस्याः तादृशी महामायादि उल्लासिका पराशक्ति प्रवर्तते समुन्मिषति इच्छा ज्ञान क्रिया रूपतया क्रमेण स्फुरति इत्यर्थः। अत एवैका तस्य इति परमशिवस्य संबंधिना भावभेदेन एषणीय ज्ञेय कार्यावभासना उदयवैचित्र्येण हेतुना भेदेन संस्थिता गृहीते इच्छादि नानात्वा। स्पष्टम्? एका परमशिवस्य संबंधिना भावभेदेन एषणीय अथवा परमशिवस्य संबंधिना भावभेदेन परमशिवस्य भाव ज्ञानेच्छा क्रिया इत्यादि एषणीय ज्ञेय कार्यावभासन उदयवैचित्र्येण हेतुना भेदेन संस्थिता गृहीत इच्छादि नानात्वा। गृहीत इच्छा ज्ञान क्रिया इत्यादि नाना रूपा या परमशिवात् सा शक्ति स्वयं प्रवर्तते। कीदृशी सा शक्ति? खेचरी मुद्रया आपूर्य शक्त्यंतम अदो समना इत्यस्य उन्मनी इत्यस्मिन् लक्ष्यहीन समन्याः उत्तरवर्ती के अधस्तना किं भवति? समनी इत्यस्य अधस्तात् व्यापिनी, व्यापिन्याः अधस्तात् भवति शक्ति। खेचरी मुद्रया पूर्यं व्यापिन्यां खेचरी मुद्रया पूर्णं समन्यं शक्त्यन्तं शक्तिदशायां शक्त्यन्तं तत्र सर्वतः यावत् नोदितश्चन्द्रः तावत् सूक्ष्मं निरञ्जनं भावग्राह्यमसन्दिग्धं सर्वावस्थुज्जितं परम् व्यापकं परमेशानम् अनौपम्यं मनामयं भवन्ति योगिनस्तत्तु तदारूढौ वरानने। तो तद्भावं प्राप्नुवन्ति तस्मिन् हे वरानने, अर्थात हे पार्वती, भगवान नेत्रनाथः ज्ञापयति कि व्यापकं परमेशानम् अनौपम्यं मनामयं योगिनः तदारूढ़ा तस्मिन् भूमिकायाम् आरूढ़ा योगिनः अनामया भवन्ति। ये बद्ध्वा पद्मासनं योगी नाभावक्षेश्वरं नशेति इति अस्माभिः पठितं तन्त्रालोके। महायोगी खे गतिं प्रतिपद्यते। पद्मासनं बद्ध्वा और नाभाव अक्षेश्वरं न्यसेत्। अक्षेश्वरम् अत्र अक्ष मालिकायाः ईश्वरः इत्यपि अर्थः भवति, किन्तु अक्षाणि इन्द्रियाणि तस्य ईश्वरः मनः। तो मनः नाभौ न्यसेत् चिन्तयेत् इत्यपि अस्य अपरः अर्थः निष्पद्यते। इति मालिनी विजयलक्षितया पूर्वोद्दिष्ट खेचरी मुद्रया शक्त्यन्तं यावत् सर्वतः प्रकारेण आपूर्य यावत् यत्र चंद्र इत्यपानो नोदितो भवेत् तावत् तदारूढ़ो तत्शक्तिपदारोहे सति सर्वतः सर्वप्रकारेण खेचरी मुद्रया यावत् खेचरी मुद्रा इत्यस्मात् चंद्र अपानस्य उदयः भवति। संधिस्थानं तत् काल किं कालाध्वा इत्यस्य चिन्तने अस्माभिः अधीतं। सार्धद्वि इति मात्रायाः अर्धं भवति। अपानस्य उदये अर्धं भवति व्यानस्य उदये। तस्य पूर्वं यावत् अपानस्य उदयः न भवति तावत् तस्मिन् आरूढः आरूढः या योगी भवति स सूक्ष्मम् अतीन्द्रियम् अर्थात इत्थं भूतं परमेश्वरेण ऐक्यं प्राप्नोति। कीदृशेन? सूक्ष्मेण अतीन्द्रियेण निरञ्जनेन अनावरणं भावग्राह्यं स्वप्रकाशम् असन्दिग्धं स्वविमर्शसारं सर्वाभिर्जागराद्यवस्थाभिरुज्झितं सर्वासामरस्यावस्थानात् परं दिग्देशादि अनवच्छेदात् व्यापकं परमेशानं स्वतंत्रम् अद्वितीयत्वात् अनौपम्यं न विद्यते आमयो महामायावच्छेदो यतो भक्तिभाजाम्।
आमयः व्याध्यादीन् संसारः वा महामाया महा अमाय अवच्छेदः यतो भक्तिभाजां तदनामयम् महामाया अवच्छेदो यतो भक्तिभाजां तदनामयम् यत् परम धाम यद् भवन्ति तन्मया जायन्ते योगिनः के योगिनः खेचरी पदम आरूढ़ाः यद्वा तस्य ताम दशाम आरूढ़ शक्ति पर्यन्तम् अवरूढ़ा तद तस्मिन् भूमिकायाम् आरूढ़ योगिनः इत्थं भूतां तन्मयतां प्राप्नुवन्ति एवं प्राप्त परत्वाभिहितस्य योगिनः ततः प्रवर्तते शक्तिः योगिनः तदनन्तरं सर्वव्यापक इत्थं भूतं महामाया अवच्छेदः भक्तिभा यदनामयं धाम भवति परमं धाम ततः शक्तिः उदेति शक्तिः ततः उदेति इत्यनेन यो उन्विषति पराशक्तिरुक्ता तत्र या पराशक्तिः प्रोक्ता या सा योनिः सर्वदेवानां शक्तीनामप्यनेकधा अग्निशोमात्मिका योनिस्तस्याः सर्वं प्रवर्तते तस्मिन् भूमिकायाम् आरूढस्य योगिनः शक्तिः प्रवर्तते सा शक्तिः सर्वदेवानां योनि देवानाम् इति पदेन कर्णेन्द्रिय चक्र देवीनां देवतानां शक्तीनाम् अनेकधा अग्निशोमात्मिका योनिः तस्याः सर्वं प्रवर्तते तत्र संग्रथिता मंत्रा त्राणवन्तो भवन्ति तत्र मंत्राणां यत् वस्तुतः यद् अर्थः भवति मननत्राणधर्मः तत् अत्र स्पष्टं भवति तत्र संग्रथिता मंत्रास्त्राणवन्तो भवन्ति सर्वेषां चैव संहारस्तदेव परमं पदम् अस्मिन् विश्वसंहारः यत् सूत्रं वर्तते प्रतिविज्ञहृदये शक्तिचक्र तत्र शक्तिचक्रे अस्य उदये सति विश्वसंहार सर्वेषां चैव संहारस्तदेव परमं पदम् सर्वेषां ये प्रपञ्चस्य संहारः तत्र विलयः भवति तस्मात् प्रवर्तते सृष्टिः यत्र संहारः भवति तदा एव पुनः सृष्टिरुदेति तस्मात् प्रवर्तते सृष्टिर्विक्षोभ्य परमं शिवम् अनौपम्यामृतं प्राप्य बिन्दुं विक्षोभ्य लीलया चंद्रोदये तदा ख्याते परमामृतम् उत्तमं बहलामृतकल्लोलं मनन्तं तत्र संस्मरेत् तो यत्र सर्वं संघ्रियते सर्वस्य सर्वेषां यत्र संहारः भवति ततः एव सृष्टेः प्रवर्तनं भवति कथं भवति विक्षोभ्य परमं शिवं परमशिवे क्षोभम् उत्पाद्य क्षोभः अत्र भवति ससृक्षोन्मेषः परमेश्वरस्य या स्वातन्त्र्यशक्तिः इच्छाशक्तिः वर्तते तस्याः उन्मेषः भवति तस्य उन्मेषेण अनौपम्यम् अमृतं भवति और बिन्दुः इत्यस्मिन् विक्षोभ लीलया तत्र परमेश्वरस्य कश्चित् बाध्यता नास्ति अतएव स्वातन्त्र्यशक्तिः तत्र लीलया एव बिन्दुं विक्षोभ्य चंद्रोदये तदा ख्याते परमामृतम् तदानीं यद् भवति तत्र चंद्रोदयः तस्य नाम चंद्रोदयस्य अपानस्य यत्र उदयः भवति तस्य चंद्रोदय इति नाम तत्र परमामृत उत्तमं परमामृतं यस्मिन् बहलामृतकल्लोल यस्मिन् अमृतकल्लोलस्य बाहुल्यं भवति तत्र अनन्तं तत्र संस्मरेत् तत्र अनन्तस्य स्मरणं क्रियते अनन्तं तत्र संस्मरेत् तत्र अनन्तस्य स्मरणं क्रियते ये अत्र मन्ये अवरोह पदेन अनन्तस्य पुनः अनन्ते भवति अनन्तस्य कस्मिंश्चित् शिरसि तत्र भवति पुरुषः प्रहसन्तमचेतनं महाप्रेतम् अनन्तस्य उपरि महाप्रेतं भवति तस्मात् प्राप्यामृतं शुद्धं स्वशक्त्या चैव कर्षयेत् मध्यमार्गेण शुश्रूणि कारणादि प्रवेदयेत् तस्मात् अमृतं ये प्रसंगः बहुधा स्पष्टं जातं स्थूल यागः आसीत् तत्र वेदी इत्यादि निर्माणं हविष्यादिभिः बाह्य यागः आसीत् तत्र उपद्रवाणां नाशाय भवति सूक्ष्म यागः भवति किं रोगादिनाशाय इदानीं परयागः क्रियते परयागे मध्यमार्गेण शुश्रूणि कारणादि प्रभेदयेत्
तत्र कारणादीनां भेदनं क्रियते। आप्यायनं प्रकुर्वीत, तत्र आप्यायनं पुरा प्रोक्तम्। आप्यायनं कस्य क्रिया आसीत्। आप्यायनं प्रकुर्वीत स्थाने स्थाने अनुक्रमात्। आप्यायनं सेचनं भवति। आप्यायमान भुवनामूर्धेश्वरीं त्वां ये सिञ्चयन्ति स्थाने स्थाने अनुक्रमात् यावद् ब्रह्मपदं प्राप्तं तस्मात् आप्यायेत अधः। अनन्तः तस्य अधस्तात् ब्रह्मपदं यावत् ब्रह्मपदं यावद् भवति। ब्रह्मपदं नाम ब्रह्मग्रन्थि। पुरा ब्रह्मपदम् इत्यनेन अत्र ब्रह्मग्रन्थि अभिप्रेतम्। आरोहे ग्रन्थयः भवन्ति। माया, पाशव, ब्रह्मग्रन्थि, रुद्रग्रन्थि, शिवग्रन्थि इत्यादि, रुद्रग्रन्थि इत्यादि ग्रन्थयः सन्ति। तो यावत् आप्यायनं तावत् आप्यायनं कुर्यात्। आप्यायनं भवति मनसा अभिषेकादिकम्, अभिषेकसदृशं भवति आप्यायनम्। आप्यायनं प्रकुर्वीत स्थाने स्थाने यनुक्रमात् यावद् ब्रह्मपदं प्राप्तं तस्मात् आप्यायते तथा। तावत् आप्यायनं कुर्यात्। ततोपि अधस्तात् जन्मस्थानपथाच्चैव स्वादिष्ठान। जन्मस्थानं केषाञ्चित् मते मूलस्थानं मूलाधारः, केषाञ्चित् मते स्वादिष्ठानं, केषाञ्चित् मते मेढ्रात् शिश्नात् द्व्यङ्गुलम् उपरि नाभेः पञ्चाङ्गुल अधस्तात् कंद भवति, तस्यैव जन्मस्थानम् अपि नाम। तो जन्मस्थानपथाच्चैव कालाग्नौ तु प्रवर्ति। जन्मस्थानम् आरभ्य कालाग्निपर्यन्तं, कालाग्निभुवनपर्यन्तम् आप्यायनं कुर्यात्। तस्य सर्वादुदाह, तदनन्तरं सकलीकरणं, तदनन्तरम् आप्यायनं। आप्यायनं कथं भवति तद् अग्रे वक्ष्यति। तदा पूर्य समन्तात्तु परिपूर्णं स्मरेत् पुरं। संपूर्णं पुरम् अर्थात शरीरं परिपूर्णं स्मरेत्। सुषुम्नामृतेनाखिलं परिपूर्णं विभावयेत्। अनन्तनाडिभिस्तत्र रोमकूपैः समन्ततः निष्क्रम्य व्यापको भूत्वा यमृतोर्मि विराकुलम् अमृतार्णव संरूढं मज्जन्तम् अमृतार्णवे। तदनन्तरं सुषुम्नामृतेन सुषुम्ना नाड्याः यत् सुषुम्नामृतं स्रवति, सुषुम्नामृतं सुषुम्ना इडा पिङ्गला इत्यनयोः परवर्ती अभ्यन्तरे अन्तरङ्गा या सुषुम्ना नाडी भवति, तेन ततः यत् अमृतं स्रवति तेन अमृतेन सम्पूर्णं विभावयेत्। अस्यैव नाम आप्यायनम्। अनन्तनाडिभिस्तत्र त्रिनाड्याः, तदनन्तरं चतुर्दशनाड्याः, तदनन्तरं द्वासप्तति, तदनन्तरं द्वासप्ततिसहस्र, तदनन्तरं सप्तकोटिनाडीनां रोमकूपादिभिः यत् समन्ततः किं निष्क्रम्य व्यापको भूत्वा अमृतस्य लहरीभिः आकुलम् अमृतस्य समुद्रे अमृतार्णव समरूढं मज्जन्तं, तत्र मज्जनादिकं कुर्वाणः और अमृतार्णवे मज्जन् तदूर्ध्वे अमृतार्णं तु प्रद्रुतं व्यापकं शिव। अमृतार्णं ये अमृत किं जकार इत्यादि, जकारे दीर्घं ह्रस्वं वा उकारं सानुस्वारम् अमृतवर्णम् प्रद्रुतं व्यापकं शिवम्। एवं समरसीभूतं यमृतं सर्वतोमुखं ज्ञानिच्छा ज्ञानक्रिया योगं शिवात्मस्वस्वरूपकं शिवात्मस्वरूपकं शिवम् आत्मस्वरूपकं निरामयमनुप्राप्य स्वानुभूत्या विभावयेत्। ललिता सहस्रनाम नामसु यत् प्रोक्तं कृष्णन जी महाराज, अयम् आयुष्करः योगः, अयम् आयुष्करः योगः कल्पनोदितः। चंद्रमंडल मध्ये तु ध्यात्वा श्रीगणताम्बिकां पंचोपचारैः संपूज्य वा सौन्दर्यलहर्यां यद्वर्तते सुधाधारासारे श्रीयुगलान्तरे विगलति प्रपंचम सिंचन्तीं पुनरपि रसाम्नाय भासा अवाप्य स्वां भूमिं भुजगनिभमध्युष्टवलयां समात्मानं कृत्वा स्वपिशिक्षिणी तत्र प्रपंचम सिंचन्ति। प्रपंचलक्षणम् एतावता यत् प्रोक्तं समनास्थानम् आरभ्य समना व्यापिनी शक्तिः, तदनन्तरं नादः, तदनन्तरं
किम् आसीत् नाडीजालं सुषुम्नामृतं नाडीजालं तदनन्तरं बिन्दुस्थानं सम्पूर्णं शरीरं यथा हृद इव निमज्ज्यामृतमये हृद इव निमज्ज्यामृतमये दधत्यन्तस्तत्त्वं किमपि यमिन तत् किल भवान् हृद इव निमज्ज तत्र इवकारः अमृतमये अत्र वस्तुतः निमज्जनम् एव सौषुम्णामृतेन सुषुम्ना नाड्या यत् अमृतस्य यः स्रावः भवति तस्मिन् निमज्य श्रीचरणः अत्र अमृतस्रावः एव सोमः इति पदेन तत्र अमृत सोमात्मकम् ये मूलम् एव एतावता अस्माभिः अधीतम् अस्य व्याख्या उद्योतम् अग्रे अध्येष्यामः अमृतेश पदं सूक्ष्मं सम्प्राप्यैव अमृती भवेत् अमृतेश पदम् अमृतस्य अमृतेश्वरेण एकीभावं प्राप्य तत्र अमृती भवति तदा असौ अमृती भूय मृत्युजित् नात्र संशयः स्थूलयागस्य फलम् आसीत् व्याध्यादि निवर्तनम् स्थूलस्य कश्चित् उपद्रवादि निवृत्तिः सूक्ष्मस्य व्याध्यादि निवृत्तिः परयागस्य फलम् अस्ति परयागस्य साक्षात् मृत्युजित् एव भवति तत् कथं भवति एतावता मीमांसितम् मृत्युजित् नात्र संशयः कालजित् स्वभगो वीरो मृत्युस्तं च न बाधते मृत्युजित् नाम मृत्योः अतीतं भवति तस्मै मृत्युः न बाधते सर्वदेवानामिति अनाशित सदाशिवेश्वर अनन्तरुद्रादीनां शक्तीनां वामाज्येष्ठादीनां ब्राह्म्यादीनां च यत वामाज्येष्ठा रौद्री अंबिका इत्यादीनां और ब्राह्मी माहेश्वरी कौमारी वैष्णवी वाराही इत्यादि इत्यासां यतश्च सा शक्ति ही अग्निशोमात्मिका योनि सा शक्ति ही अग्निशोमात्मिका योनि तथैव सोम प्रधाना यतः तस्याः सर्वं प्रवर्तते उद्भवति सोम प्रधाना या योनि कारणं ततः सोमात् एव सर्वं प्रवर्तते उद्भवति अतएव अग्निशोमात्मशक्ति प्रकृति विश्वम अग्निशोममयमेव तथा च अग्निरप्या अपि आह्लादयति हिममपि च दहाति इति तत्त्वविद आहो तो विश्वम अग्निशोमम संपूर्णम विश्वम अग्निमयम और चंद्रमयम विश्वम तो अग्नि चंद्र संयोगेनैव वह्नेर आह्लादकत्वं भवति वह्नि आह्लादयति हिममपि च दहति प्रगालयति इति तत्त्वविद आहु किंच तत्र अग्निशोमात्म शक्तिधामनि संग्रथिताः तद्वीर्यसारत्वेन उच्चारिता मंत्राः त्राणवन्तः सिद्धिमुक्तिदाः इति शक्ति तस्मिन् दशायां मंत्रा भवन्ति मंत्राः त्राणवन्तः भवन्ति सिद्धिमुक्तिदाः इति शक्तेः स्थितिहेतुत्वम् उक्तं शक्ति इति दशायां शक्तिभूमिकायां श्रीचक्रेपि शक्तिः यत् शक्तिः भवति नादान्तशक्तिः अर्थात् अंतर्दशारे तत्र मंत्रेश्वराः मंत्रमहेश्वराणां स्थितिर्भवति तो अस्मदादीनां नित्याषोडशकारणवादी रीत्या तत्र मंत्रसिद्धिर्भवति यत एवं भूता एषा शक्तिः तस्मात् परं शिवं विक्षोभ्य समनापदा अवरोहणेन सृष्टुन्मुखं कृत्वा तत्र अनौपम्यम् इति परमानन्दमयममृतं प्राप्य बिन्दुमिति महाप्रकाशात्मक समनारूढं भाव धाम लीलया स्वातन्त्र्यक्रीडया विक्षोभ्य सृष्टिप्रसरोन्मुखं विधाय तदा चन्द्रोदये अपानोल्लासे ख्याते सति ततएव शाक्तात् धाम्न उदितं परमामृतमुत्तमम् आनन्दरसप्रधानं बहला अमृतकल्लोला यत्र बहला इत्यस्य अर्थः मन्ये बहनशीला भवति अथवा बाहुल्यं भवति बहुलम् अमृतकल्लोलाः सुसितसुधा प्रसरा यस्य तादृक् अनन्तमनवच्छिन्नं तत्र स्मरेत ध्यायेत
ये भावयन्त्यमृतवाहिभिरश्मिजालैराप्यायमान भुवनाम् अमृतेश्वरीं त्वाम्। अतः अमृतेश्वरः शक्ति शाक्त पक्षे अमृतेश्वरी अमृतवाहिभिरंशुजाले समना ये द्वादशान्तम् आरभ्य अमृतवाही अंशुजालः अमृतवाही अंशुजालः भवति सौषुम्णम् अमृतवाहिभिरंशुजालैराप्यायमान भुवनां यद् भुवनां तत् ब्रह्मपर्यन्तं ब्रह्मस्थानपर्यन्तं तथा अधोधः कालाग्निरुद्रपर्यन्तम् आप्यायमान भुवनां तत्र शरीरे पूर्ण आत्मनः पूर्णत्वं विभाव्य आप्यायमान भुवनामृतेश्वरीं त्वाम् आप्यायमान भुवनामृतेश्वरीं त्वाम् ये भावयन्त्यमृता बाहिरंशुजालैराप्यायमान भुवनामृतेश्वरी त्वां ते लङ्घयन्ति ननु मातरलङ्घनीयां ब्रह्मादिभिः सुरवरैरपि कालकक्षा। ब्रह्मादिभिः यत् या कालकक्षा लङ्घयितुं न शक्यते एवं ये आप्यायनं कुर्वन्ति भगवत्याः यद्वा मृत्युजित् भट्टारकस्य स्थानात् कालाग्निरुद्रपर्यन्तं ते किं भवन्ति ब्रह्मादीनि आदि शब्दात् पूर्वोक्तं चक्राधारादि सर्वं प्रवेदयेत् निषिञ्चेत। ये ब्रह्मादीनि ब्रह्मणः स्थानं यद् भवति जननस्थानं ये अस्य ये षट् किं ग्रन्थीनाम् आधाराणां वा स्थितिः शरीरे तत्सर्वं मनसि स्थापनीयम्। एतदेव आप्यायनम् इत्यादिना अनेन स्फुटीकृतम्। आप्यायमानं किम् आप्यायनम् एतावता यद्व्याख्यातं तत् आप्यायनं भवति। सर्वादौ भवति कालाग्निकोटि रुचिमम्ब षडध्वशुद्धौ। कालाग्निकोटि इत्यनेन उपरि यदानीम् आरोहे षडध्वशुद्धिर्भवति आप्लावनेषु भवति अमृतौघवृष्टिम्। आप्लावनम् आप्यायनम् एव आप्लावनम् अमृतौघवृष्टिम्। देहं स्मरेत् समन्तात् परिपूर्णं शरीरं स्मरेत् ततः सर्वरोमकूपैः प्रसृत्य अन्तर्बहिरासादित व्याप्तिः सर्वदिक्कम् अमृतार्णव प्लावन समरसीभूत परमामृतरूपम् इच्छा ज्ञान क्रिया शक्तिकचितं परमशिवरूपं निरामयम् आत्मानं चिन्तयेत्। एवं सूक्ष्म ध्यानाद् विजित मृत्युरासादित परम सौभाग्यो अमृतेश तुल्यो भवति। अत्र अमृतेश तुल्यो भवति इति एतेषां काश्मीरिकाणां मते शिवतुल्यः जायते। शिवतुल्यो जायते। अत्र अस्माकं मते शिवस्य सद्वितीयत्वाभावात् समानाधिकत्वं न भवति, तत्तुल्यं भवितुं न शक्नोति। एको रुद्र न द्वितीयाय तस्थुः। तो शिवतुल्यः न भवति, रुद्रतुल्यः भवति। रुद्राणाम् अनेकत्वात् रुद्रतुल्याः यः कश्चिदपि वरं भूयात् स भवति। स व्रजति शिवलोके रुद्रतुल्यस्तथात्र प्रचुरतरधनायुः पुत्रवान् कीर्तिमांश्च। तो अत्र मूले तु लिखितम् अमृतेश पदं सूक्ष्मं सम्प्राप्ये वामृती भवेत् तदा साउ अमृती भूयः मृत्युजित् नात्र संशयः। स मृत्युजित् एव भवति। किन्तु ये क्षेमेन्द्रः लिखति अमृतेश तुल्यो भवति। इवकारेण तत्र तुल्यः तत्र समानाधिकवर्जिताः तत् तुल्यत्वं न भवति। सद्वितीयत्वाभावात् अमृतेश तुल्यः न भवति। कालस्य वञ्चनं सूक्ष्मं मया ते प्रकटीकृतं न कस्यचित् मया ख्यातं तत्र ते भक्तवत्सले। भगवान् नेत्रनाथः पार्वत्यै कथयति कि कालस्य ये अस्य अस्माकं साधु इत्यस्य गोरक्ष अस्मिन्नपि प्राकृतभाषायामपि वर्तते। यथा भवतां किं तिरुक्कुराल् इति नामधेयः भवन्ति।
त्रिपुर तद्वतिहापि वर्तते। उन्मनि नादम बैठक ऐसे योगी काल ठगाई। उन्मनी अवस्थायाम उपविश्य योगी एवं कालम वंचयति। कालस्य वंचनम सूक्ष्मम् मया ते प्रकटीकृतम् न कस्यचित् मया ख्यातम् त्वदृते भक्तवत्सले। तवैव पराग्रहेण एकव्रताया मया प्रकटीयतो हि भवती परानुग्रह अनुजिगृक्षया एव एवं पृष्टवती अतएव मया प्रकटीकृतम्। श्रीनेत्रोद्योते सूक्ष्मध्यानरूपणं नाम सप्तमोऽध्यायः। अधिकारः अष्टमोऽधिकारः श्वः भविष्यति। ओम धवलनलिनराजतचन्द्रमध्ये निषण्णं करधतवरपाशं साभयं साङ्कुशं च अमृतवपुषमिन्दुक्षीरवर्णं त्रिनेत्रं प्रणमत सुरपन्त्यं सुसम्पादयन्तम्। प्रणमामि प्रणमामि त्वकरकलितमुद्रा वेदपाशाक्षमालां स्फटिकरजतमुक्तां गौरमीशं नमामि। प्रणमामि। दिवाकर महाभाग गृहे सर्वं कुशलं प्रणम्यन्ते स्वामी चरण। भवतां मातुः उद्यापनं जातं भवताम् आशीर्वादेन सर्वं सम्यक् प्रकारेण जातं। जी अच्छा नारायण प्रणम्यन्ते प्रणमामि।